इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् जम्मू कश्मीर राज्यस्य निवासिभिः राष्ट्रपितुः महात्मा गांधिनः ग्राम स्वराजस्य सकाररूपं प्रदत्तम्। जम्मू कश्मीरस्य एकविंशतिः लक्ष जनाः आयुष्मान भारत प्रधानमन्त्री जनारोग्य सेहत योजना इत्याख्यया योजनया लाभान्विताः भविष्यन्ति। केन्द्रीयो गृहमन्त्री अमितशाह अद्य गौहाट्याम् आमीन गांवस्थले एकस्मिन् कार्यक्रमे नैकासां विकास परियोजनानां शुभारम्भम् अकरोत्। देशे कोविड 19 संक्रमणात् विमुक्तानां जनानां प्रतिशतता सम्प्रति संवर्ध्य 95.78% संवृत्ता। अपि च ऑस्ट्रेलिया देशस्य मेलबर्न नगरे ऑस्ट्रेलिया भारत देशयोर्मध्ये अनुवर्तमानायां द्वितीय क्रिकेट निकष स्पर्धायां प्रथम पर्याये भारतेन क्रीडकस्य हानौ 33 धावनांकाः समर्जिताः। कोविड महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यति। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु। सामाजिकदौर्यं परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विशदीकृत्य प्रधानमन्त्रिणा नरेन्द्रमोदिना स्थानीय निकाय निर्वाचनानि पारदर्शितायै आयोजयित्ं जम्मू कश्मीर प्रशासनं श्लाघितम्। लोकतन्त्रस्य सफलतायै अम्ना जनाः वर्धापिताः। प्रोक्तं च यत् जनपद विकास परिषद निर्वाचनानि अपि जम्मू कश्मीर राज्ये सद्यैव साफल्येन समायोजितानि। राज्यस्य निवासिभिः राष्ट्रपितुः महात्मा गांधिनः ग्राम स्वराजाय सकाररूपं प्रदत्तम्। प्रधानमन्त्री नरेन्द्रमोदी अद्य दृश्यांकन संवाद तन्त्र माध्यमेन जम्मू कश्मीर वासिभ्यः आयुष्मान भारत प्रधानमन्त्री जनारोग्य सेहत इत्याख्यायाः स्वास्थ्यलाभ सुरक्षायाः शुभारम्भम् अकरोत्। अनया योजनया 21 लक्ष जनाः लाभान्विताः भविष्यन्ति। अत्रावसरे प्रधानमन्त्रिणा प्रोक्तं यत् प्रशासनं केन्द्रशासित प्रदेशस्य समग्र विकासाय प्रतिबद्धमस्ति। आयुष्मान भारत सेहत इत्याख्यायाः योजनायाः अन्तर्गतं जम्मू कश्मीरस्य प्रत्येकं लाभार्थिभ्यः 5 लक्ष रूप्यकाणि यावत् निःशुल्कं चिकित्सा सौविध्यं प्रदास्यति। श्रीमोदी प्रत्यपादयत् यत् योजनायामस्यां चिकित्सा सौविध्यं जम्मू कश्मीरस्य प्राशासनिक चिकित्सालयान् अतिरिच्य सम्पूर्णदेशे अपि उपलप्स्यते। अत्रावसरे गृहमन्त्री अमितशाह जम्मू कश्मीरस्य उपराज्यपाल मनोज सिन्हा च उपस्थितौ अवर्तताम्। केन्द्रीयो गृहमन्त्री अमितशाह अद्य गौहाट्याम् आमीन गांवस्थले एकस्मिन् कार्यक्रमे नैकासां विकास परियोजनानां शुभारम्भम् अकरोत्। गौहाट्याम् अपरस्य आयुर्विज्ञान महाविद्यालयस्य स्थापना समारोहे केन्द्रीय गृहमन्त्री मुख्यातिथित्वेन उपस्थितोऽभवत्। अत्रावसरे राज्यस्य मुख्यमन्त्री सर्वानन्द सोनोवालः तदीय मन्त्रिमण्डलीय सहयोगिनश्च उपस्थिताः अवर्तन्त। गृहमन्त्री भाजपा नेतृणाम् उपवेशने अपि उपस्थास्यति। राजमार्ग परिवहन सूक्ष्म लघु मध्यमोद्योग मन्त्री नितिन गडकरी प्रावोचत् यत् प्रशासनं राष्ट्रस्य पृथक् पृथक् भागान् संयोजयित्ं 22 हरित राजमार्गाणां निर्माणं विदधाति। अयं पदक्षेपः सम्पूर्णराष्ट्रे आवागमने सारल्यम् उपपादयिष्यति। नितिन गडकरिणा साकम् अयं संवादो रात्रि 17:00 आकाशवाण्याः एफएम गोल्ड इति प्रवाहिकातः श्रोतृभिः श्रोतुं शक्यते। भारते कोविड 19 संक्रमणात् स्वास्थ्यलाभमितिः संवर्ध्य 95.78% संवृत्ता।
इदानीं यावत् प्रायः चत्वारिंशत् सहस्राधिक सप्तनवति लक्षमिताः रोगिणः आरोग्यं प्राप्तवन्तः। स्वास्थ्यमन्त्रालयानुसारेण विगते अहोरात्रे द्विशताधिक द्वाविंशतिः सहस्र जनेष् संक्रमणस्य पुष्टिरजायत। भवन्तः भवत्यश्च संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः श्रण्वन्ति। सममेव कार्यक्रमोऽयम् आकाशवाण्याः वेबफलके www.newsonair.com इत्यत्र अथ च आकाशवाण्याः यूट्यूब वाहिकायाम् अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी श्वः आकाशवाण्याः मन की बात इत्यस्मिन् कार्यक्रमे देशविदेशस्थैः जनैः साकं निजविचारान् विनिमयीकरिष्यति। मासिक रेडियो श्रृंखलायाः अयं कार्यक्रमः श्वः प्रातः एकादशवादने आकाशवाण्याः दूरदर्शनस्य च सर्वास् वाहिनीष् श्रुतिगम्यो भविष्यति। सममेव कार्यक्रमोऽयम् आकाशवाण्याः वेबफलके www.newsonair.com इत्यत्र न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र चापि उपलब्धो भविष्यति। सममेव आकाशवाण्याः दूरदर्शनस्य प्रधानमन्त्री कार्यालयस्य सूचना प्रसारण मन्त्रालयस्य च यूट्यूब वाहिनीष् अपि एषः कार्यक्रमः प्रसारयिष्यते। भाजपा नेता दुष्यन्त कुमार गौतमः प्रावोचत् यत् कांग्रेस दलं कृषकाणां विरोध प्रदर्शनं हिंसकान्दोलनत्वेन परिवर्तयितुम् इच्छति। अद्य नवदिल्ल्यां वार्ताहरैः सह सम्भाषणे दुष्यन्त कुमार गौतमः अवोचत् यत् पंजाब राज्ये भाजपा कार्यकर्तृभिः कृषकैः च पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयिनः जयन्ती श्वः आमानिता। आरक्षिभिः च गतदिने ते आक्रान्ताः। अमुनोक्तं यत् पंजाबारक्षिबलस्य कार्याचरणं कांग्रेस दलप्रायोजितम् अवर्तत। अथ च यदि भाविदिनेष् देशे हिंसकान्दोलनं भविष्यति चेत् तत् विपक्षिदलानाम् उत्तरदायित्वमेव भविष्यति। प्रियश्रोतारः, संस्कृतजगत्सम्बद्धैः विभिन्नक्रियाकलापैः संवलितस्य संस्कृतसाप्ताहिकी इति विशिष्टकार्यक्रमस्य प्रसारणम् आकाशवाण्याः एफएम गोल्ड प्रवाहिकातः प्रतिशनिवासरं पूर्वाह्ने 20:11 प्रसार्यते। अस्य कार्यक्रमस्य पुनः प्रसारणं तदग्रिमे दिने प्रतिरविवासरेऽपि तस्मिन्नेव काले श्रोतिभिः श्रोतुं शक्ष्यते। आकाशवाण्याः वेबफलके www.newsonair.com इत्यत्र न्यूज ऑन एआईआर इति यूट्यूब वाहिकायामपि अयं कार्यक्रमः उपलब्धो भविष्यति। पत्रसूचनाकार्यालयः तेषां पत्रकाराणां विवरणस्य संकलनं विदधाति येषां मृत्युः कोविड संक्रमणकारणेन अभवत्। अस्योद्देश्यं तादृशपत्रकाराणां परिवारेभ्यः साहाय्यप्रदानं विद्यते। विवरणसंकलनाय पत्रसूचनाकार्यालयस्य अन्तर्जालपटले प्रारूपमेकम् उपस्थापितमस्ति। आवश्यकपत्राणां सूचिरपि तत्र विद्यते। राजस्थानं वित्तमन्त्रालयस्य सुगमतया वाणिज्यसौविध्यस्य सफलतया प्रवर्तनकर्तृष् षड् राज्येष् सम्मिलितम्। इदानीं राजस्थानं मुक्तविपणौ 31.7 लाख करोडरूप्यकाणाम् अतिरिक्तं ऋणं स्वीकर्तुं क्षमते। ऑस्ट्रेलियादेशस्य मेलबर्ननगरे अनुवर्तमानायां भारत ऑस्ट्रेलिया दलयोः द्वितीय क्रिकेट निकष स्पर्धायां प्रथमे दिने क्रीडावसानं यावत् ऑस्ट्रेलियादलेन प्रथमपर्याये 95.1 लाख धावनांकाः समर्जिताः। प्रत्युत्तरे भारतेन क्रीडकैकस्य हानौ 37 धावनांकाः समर्जिताः इति वार्ताः।